इदानीं वार्ताः विस्तरेण श्रूयन्ताम्। ब्राजील देशस्य राष्ट्रपतिः लूला डा सिल्वा इत्येषः निर्धनता बुभुक्षोन्मूलनाय वैश्विकसङ्घटनस्य समारम्भेण सममेव 20 प्रमुखार्थव्यवस्थानां समूहपरस्य शिखरसम्मेलनस्य समारम्भं कृतवान्। राष्ट्रपतिः लूला डा सिल्वा इत्येषः कथितवान् यत् जलवायुपरिवर्तनस्य विनाशकारी प्रभावः सकले अपि संसारे द्रष्टुं शक्यते। एतं दुष्प्रभावमुद्दिश्य कार्याचरणार्थं तेन नेतारः निवेदिताः। ब्राजील देशे G20 इति शिखरसम्मेलनार्थं प्राप्तवन्तः विश्वस्य नेतारः यूक्रेन युद्ध पश्चिमैष्या सङ्कटसन्निभानां वैश्विकप्रकरणानां यथा शीघ्रं समाधानाय बलं प्रदत्तवन्तः। सम्मेलने अत्र कूटनीतिमाध्यमेनैव समेषां वैश्विकसमस्यानां समाधानान्वेषणार्थं बलं प्रदत्तं गतम्। घोषणापत्रे लिखितमस्ति यत् शान्तिद्वारा एव सततविकाससमृद्धिः सम्भवा। तावत् अनेकैः विषयैः सममेव एतस्मिन् घोषणापत्रे गाजा लेबनान स्थलयोः व्यापकसङ्घर्षविरामस्य अपि समर्थनं कृतमस्ति। ब्राजील देशे आयोज्यमाने G20 इति शिखरसम्मेलने महत्वपूर्णेषु प्रकरणेषु चर्चा समाचर्यमाणा अस्ति। तावत् G20 शिखरसम्मेलने सामाजिक समावेशन बुभुक्षा निर्धनं विरुध्य संघर्षविषये आयोजिते सत्रे सम्बोधनक्रमे प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपतये लूला इत्येतस्मै अध्यक्षतायै वर्धापितवान्। सममेव असौ कथितवान् यत् अस्माभिः समावेश विकासे, महिलानां नेतृत्वे विकासे अथ युवा शक्ति विषये ध्यानं केन्द्रितम् अस्ति। प्रधानमन्त्री इतोपि स्पष्टं कथितवान् यत् एका पृथ्वी, एकः परिवारः, एकं भविष्यम् इति विषयः शिखरसम्मेलने तथैव प्रासङ्गिकः अस्ति यथा गतवर्षे आसीत्। इतः पूर्वं ब्राजील देशस्य रियो डी जेनेरो स्थले आयोजिते G20 इति शिखरसम्मेलने सहभागार्थं प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः स्वागतं राष्ट्रपतिः लूला डा सिल्वा इत्येषः कृतवान्। अवधेयं यत् भारतं ब्राजील देशे प्रवर्तमानस्य G20 शिखरसम्मेलनस्य चर्चाप्रकरणेषु सक्रियं योगदानं करोति। तत्रैव ब्राजील देशं गतः प्रधानमन्त्री नरेन्द्र मोदी पुर्तगाल देशस्य प्रधानमन्त्रिणा लुइस मोंटेनेग्रो इत्यनेन समम् अपि मन्त्रणां कृतवान्। उभयोः देशयोः मध्ये सुदीर्घकालतः नवीकरणीयोर्जादिक्षेत्रेषु प्रवर्तमानं सहयोगं वर्णितवान्। एतदतिरिच्य नेतृद्वयेन रक्षासम्बन्धानाम् अथ जनानां मध्ये पारस्परिकसम्बन्धसुदृढीकरणम् अवलम्ब्य अपि चर्चा कृता। वार्ता संदर्भे प्रधानमन्त्री स्वीये सामाजिके सञ्जालपटले X इत्यत्र लिखितवान् यत् अस्माकं वार्ता आर्थिकसम्बन्धेषु नूतनोर्जा सञ्चारमुद्दिश्य सञ्जाता। नवीकरणीयोर्जादिषु क्षेत्रेषु सहयोगपराः अनेके अवसराः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी ब्राजील देशे G20 शिखरसम्मेलनावधौ इंडोनेशिया देशस्य राष्ट्रपतिना प्रबोवो सुबियांतो इत्यनेन महत्वपूर्णं द्विपक्षीयम् उपवेशनमपि समाचरितवान्। अत्रान्तरे व्यापार, सुरक्षा, स्वास्थ्य सेवा, नवीकरणीयोर्जा सन्निभेषु क्षेत्रेषु सहयोगसमेधनम् उद्दिश्य चर्चा समाचरिता। तावत् प्रधानमन्त्री मोदी इंडोनेशिया देशेन समं रणनैतिकसहभागितायाः सुदृढीकरणाय बलं प्रदत्तवान्। स्वीये सामाजिके सञ्जालपटले X इत्यत्र प्रधानमन्त्री लिखितवान् यत् अस्माकं वार्ता व्यापार, सुरक्षा, स्वास्थ्य, सेवौषधानि समेत्य अन्येषु क्षेत्रेषु सम्बन्धपरिष्करणे केन्द्रिता आसीत्। तत्रैव विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः कथितवान् यत् भारतं पारम्परिकादिषु नवीनक्षेत्रेषु इंडोनेशिया देशेन समं सम्बन्धान् इतोपि दृढयितुं प्रतिबद्धमस्ति। तावत् प्रधानमन्त्री नरेन्द्र मोदी तत्र ब्राजील देशे G20 शिखरसम्मेलनावधौ संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिं जो बाइडेन इत्यमुम् अथ ब्रिटेन देशस्य स्वीयं समकक्षं कीयर स्टार्मर इत्यमुम् अपि मिलितवान्। अत्रान्तरे व्यापार, संस्कृत्यादान प्रदानादि विषयेषु चर्चा समाचरिता। प्रधानमन्त्री नरेन्द्र मोदी इटली देशस्य प्रधानमन्त्रिपदासीनया जियोर्जिया मेलोनी इत्यनया समम् अपि मेलनं समाचरितम्।
नेतृद्वयेन रक्षा सुरक्षा व्यापार संस्कृति शिक्षादिषु क्षेत्रेषु सम्बन्धसुदृढीकरणम् आलक्ष्य विचारः कृतः। तावत् प्रधानमन्त्री नरेन्द्र मोदी फ्रांस देशस्य राष्ट्रपतिम् इमानुएल मैक्रोन् इत्यमुम् अपि सम्मिल्य अन्तरिक्षोर्जादिषु क्षेत्रेषु द्विपक्षीय सहयोग समेधनम् उद्दिश्य चर्चां कृतवान्। गृहमन्त्री अमित शाहः मणिपुर स्थितिम् आलक्ष्य उच्चाधिकारिभिः सह उपवेशनं कृतवान्। अत्रावधौ गृहमन्त्री राज्ये शान्तिस्थापनाय सबलम् अधिकारिणः पृष्टवान्। गृहमन्त्रालयेन तावत् अतिरिक्तरूपेण 50 सैनिकबलानां गणाः मणिपुरे नियुक्तुं निर्णीतम् अस्ति। गृहमन्त्रालयस्य च आदेशस्य अनन्तरं NIA द्वारा मणिपुर हिंसा प्रकरणानाम् अन्वीक्षणकार्यं स्वहस्तगतं कृतम्। संस्था एषा मणिपुरे हिंस्रसम्बद्धानां त्रयाणां प्रकरणानाम् अन्वीक्षणं कुरुते। देशस्य राजधान्यां नवदिल्ल्यां समीपवर्ति क्षेत्रेषु च वायुप्रदूषणस्तरः अतिनिकृष्टस्थित्याम् अस्ति। अनेन जनाः सन्त्रस्ताः सन्ति। दिल्ल्यां वायुगुणवत्ता सूचकाङ्कः 400 अङ्कतः उपरि एव आकल्यते। नेत्रेषु दाहः श्वासगतसमस्याः च अनुभूयमानाः सन्ति। श्रेणीकृतप्रतिक्रियापर कार्याचरणयोजनायाः चतुर्थः स्तरः अपि साम्प्रतं प्रशासनेन प्रवर्तितः अस्ति। प्रदूषणस्य प्रभावः शिक्षणसंस्थानेषु अपि दृश्यमानः अस्ति। दिल्ली विश्वविद्यालयेन अथ जवाहरलाल नेहरू विश्वविद्यालयेन अन्तर्जालमाध्यमेन कक्षाः सञ्चालयितुं निर्णीतमस्ति। दिल्ली विश्वविद्यालये तावत् नवंबर मासस्य 23 दिनाङ्कं यावत् अथ जवाहरलाल नेहरू विश्वविद्यालये 22 दिनाङ्कं यावत् अन्तर्जालमाध्यमेन कक्षाः आयोक्ष्यन्ते। तावत् विश्वविद्यालयस्तरे अपि 10वी 12वी कक्षयोः कृते अपि विद्यालयाः पिहितीकृताः सन्ति। अथ एतयोः कक्षयोः अपि अध्ययनम् अन्तर्जालमाध्यमेन एव भविष्यति। प्रवर्तन निदेशालयेन तमिलनाडु पश्चिम बंगाल कर्नाटक उत्तर प्रदेश मेघालय पंजाब इत्येतेषां राज्यानां 22 परिसरेषु अन्वीक्षणाभियानं समाचरितम्। एतत् अन्वीक्षणाभियानं सैंटियागो मार्टिन इत्यस्य अथ तत्सम्बद्धानां फ्यूचर गेमिंग होटल बिजनेस सर्विसेज प्राइवेट लिमिटेड इत्येतेषां समवायानां कृते प्रवर्तितम् अस्ति। प्रवर्तन निदेशालयेन अन्वीक्षणमेतत् PMLA इत्यस्य 2020 प्रावधानानुसारं कृतम्। प्रवर्तन निदेशालयेन तत्र अन्वीक्षणावधौ आपत्तिजनकानि पत्रकाणि आङ्किकीयानि उपकरणानि रोक्कधनं च अवाप्तानि। सहैव प्रायः 12.5 कोट्यधिकरूप्यकाणां FDR इति संरक्षितधनपत्रकाणि अधिकारे स्थापितानि। प्रवर्तन निदेशालयेन 6.24 कोटिरूप्यकाणि अपि संगृहीतानि सन्ति। प्रयागराजे आगामी वर्षे आयोक्ष्यमाणाय सनातन परंपरायाः बृहते समागमाय महाकुंभाय सज्जताः चरमं स्पृशन्ति। कुंभक्षेत्रे साधूनां सतां च गमनागमनम् अभिवृद्धमस्ति। तत्रैव महाकुंभक्षेत्रे विभिन्नाभ्यः साधु परंपराभ्यः सन्यासी संस्थाभ्यः वा आवासादि प्रक्रिया सम्बद्धं कार्यमपि आरब्धम्। तावत् सोमवासरे अष्टक्रमिकं भारत नेपाल SSBAPF इत्येतत् त्रिदिवसीयं समन्वयोपवेशनं सम्पन्नम्। भारतीय सशस्त्र सीमा बलस्य महानिदेशकस्य अमृत मोहन प्रसादस्य अथ नेपाल सशस्त्रारक्षिबलस्य आरक्षि अधिकारिणः राजू आर्यल इत्यनयोः अध्यक्षतायाम् उपवेशनमिदम् आयोजितं गतम्। उभयोः पक्षयोः उपवेशनावधौ परस्परं सार्थकचर्चा संवृत्ता। नवंबर मासस्य 20 दिनाङ्कतः 28 दिनाङ्कं यावत् गोवानगरे 55तमस्य भारतीयान्ताराष्ट्रिय चलच्चित्रमहोत्सवस्य आयोजनं जायेत। तावत् एतस्य 55तमस्य भारतीयान्ताराष्ट्रिय चलच्चित्रमहोत्सवस्य आयोजनसन्दर्भे अतिचिरम् एव सूचना प्रसारण मन्त्रालयस्य सचिवः संजय जाजू इत्यसौ चलच्चित्रोद्योगे कर्मरतान् जनान् सोत्साहं प्रतिभागितार्थम् अध्यर्थितवान्। सूचना प्रसारण मन्त्रालयस्य सचिवः तावत् तेलुगु चलच्चित्रोद्योग जगतः अपि जनान् महोत्सवे एतस्मिन् विशिष्य प्रतिभागितार्थं निवेदितवान् अस्ति। So we have come here to
for 4 purposes. Importantly, sending out the invite for the International Film Festival of India, which is going to happen in Goa starting 20th November. We had a very good meeting with all the film councils and chambers and producers, and I'm sure that participation from the Telugu film industry will be good. एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।